नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। प्रमुख चलचित्र शब्दानुकरण तारं कलाभवन नवास् मृतः अस्ति। चोटानिक्कर वृन्दावन रेसिडेन्सी इति वासस्थले शुक्रवारौ रात्रौ 8:30 सः मृतः अस्ति। स्नानसमयात् पूर्वं हृदयाघातेव सः मृतः इति मन्यते। शनिवासरे कळमश्शेरी वैद्यकीय कलाशालायां पोस्ट्मार्टम प्रक्रिया अजायत। प्रशस्त नाटक चलचित्र नटस्य अबूबकर महोदयस्य पुत्रः भवत्ययम्। शब्दानुकरण कलारंगे प्रविष्टः सः कलाभवन संघस्य प्रवेशनात् परं प्रशस्तिं प्राप। बहुषु चलचित्रेषु स्वस्य अभिनयपाटवं प्रकटयन्नेव अवर्तत। अस्य भार्या रहना च चलचित्रतारं भवति। 3 पुत्राणि सन्ति। सोदरः नियास् बक्कर् च अभिनेता भवति। वयनाड जिल्लायां चूरल्गिरि मुण्डगै भूस्खलने दुरन्तबाधितानां जनानां ऋणानां निष्कासनकर्म कदा भविष्यतीति उच्चन्यायालयः केन्द्रनिर्णयः वक्तुं न शक्यते इति अडिशनल सोलिसिटर जनरल ARC सुन्दरेशस्य निवेदनात् परमेव उच्चन्यायालयस्य प्रतिकरणम्। दुरन्तं सम्प्राप्य एकवर्षमतीत्यापि केन्द्रसर्वकारस्य मौनम् अपलपनीयमिति उच्चन्यायालयः अभिप्रैति स्म। ऋणनिष्कासने विषये केरलसर्वकारेण कृता मातृका केन्द्रीयसर्वकारेण अपि प्रकटनीया इति उच्चन्यायालयः सूचितवान्। केन्द्रनिर्णय आवेदने समयः आवश्यकं भवतीति आवेदने केन्द्रसर्वकारस्य अपेक्षा ऑगस्ट मासस्य 13 दिने परिगणयितुम् उच्चन्यायालयः निश्चिकाय। धन्यवादः।